मार्जन परन्तप एष तुद्ये सतः प्रोक्तः विभूतिर्वे सरो मया यद्विभूतिमत्सत्त्वं तं श्रीमतूचितमेव वा तदेवावसत्यत्वं मम तेजोंससम्भवम् अथवा बहुनैतेन किं ज्ञातेन तवार्जुन इष्टव्याजमिदं कृष्णम् एकांशेन हितो जगत्। ओम तत्सु श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे अहं सर्वपापेभ्यो मोक्षयिष्यामि। ओम नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। आत्मसंहितं यद्वयोगं वचस्तेन मोहोऽयं विगतो मम भवाप्ययं हि भूतानां श्रुतो विस्तरशो मया त्वत्तः कमलपत्राक्ष माहात्म्यमपि चाव्ययम् एवमेतद्यथा तत्त्वम् आत्मानं परमेश्वर द्रष्टुमिच्छामि ते रूपम् ऐश्वरं पुरुषोत्तम मन्यसे यदि तच्छक्यं मया द्रष्टुमिति प्रभो योगेश्वर ततो मे त्वं दर्शयात्मानमव्ययम्। श्रीभगवानुवाच पश्य मे पार्थरूपाणि शतशोधसहस्रशः नानाविधानि दिव्यानि नानावर्णाकृतीनि च पश्यादित्यां वसून् रुद्रान् अश्विनौ मरुतस्तथा बहून्यदृष्टपूर्वाणि पश्याश्चर्याणि भारत इहैकस्थं जगत्कृष्णं पश्याद्य सचराचरम्। मम देहे गुणाकेश यच्चान्यद्रष्टुमिच्छसि न तु मां शक्यसे द्रष्टुम् अनेनैव स्वचक्षुषा दिव्यं ददामि ते चक्षुः पश्य मे योगमैश्वरम्। संजय उवाच एवमुक्त्वा ततो राजन् महायोगेश्वरो हरिः दर्शयामास पार्थाय परमं रूपमैश्वरम्। अनेकवक्त्रनयनम् अनेकाद्भुतदर्शनम् अनेकदिव्याभरणम् दिव्यानेकोद्यतायुधम् दिव्यमाल्याम्बरधरम् दिव्य परं भूय प्रवक्ष्यामि ज्ञानमुत्तमं यज्ञात्वा सर्वे परां सिद्धिमितो गतः। ज्ञानमुपास्य मम साधर्ममागतः सर्वे विनोपजायन्ते प्रलयेन व्यदर्शिता मम योगी ब्रह्मः तस्मात् गर्भं ददाम्यहम् सम्भवः सर्वभूतानां ततो भवति भारत सर्वयोनिषु कौन्तेय मूर्तयः समभवन्ति तस्मात् ब्रह्म महद्योनि अहं बीजप्रदः पिता सत्यं रजस्तमः गुणः गुणसम्भवाः निबन्धे महाबाहो देहे देहे नवव्यमम् तत्र सत्त्वं निर्मलात्वं प्रकाशकर्णामयम् सर्वधर्म परित्यज्य मामेकं शरणं व्रज। ओम नमो भगवते वासुदेवाय मोक्षसंन्यासयोगम्। अर्जुन उवाच संन्यासस्य महाबाहो तत्त्वमिच्छामि वेदितुम् ऋषिकेश पृथक्केशि निषूदन। ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे मोक्ष संन्यास योगो नाम अष्टादशोऽध्यायः। हरि ओम्। नारायणो नरः अशङ्केयो प्रमेयात्मा विशिष्टः सिद्धसङ्कल्पः सिद्धिसाधनः वृषभो विष्णु नारायणो विष्णु वासुदेवो विरक्षतो
वासुदेवो विरक्षतो नमः इदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानाम् अशेषेण प्रकीर्तितम् य इदं शृणुयात् नित्यं यच्चापि परकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सोमुत्रेण च मानवः वेदान्तगोत्रास्य शक्तियो विजयी भवेत् निवासाय मङ्गलम्।